अथ श्रीत्रिपुरसुन्दरी स्तोत्रम्। श्वेतपद्मासनारूढां शुद्धस्फटिकसन्निभां वन्दे वाग्देवतां ध्यात्वा देवीं त्रिपुरसुन्दरीम्। शैलाधिराजतनयां शङ्करप्रियवल्लभां तरुणेन्दुनिभां वन्दे देवीं त्रिपुरसुन्दरीम्। सर्वभूतमनोरम्यां सर्वभूतेषु संस्थितां सर्वसम्पत्करीं वन्दे देवीं त्रिपुरसुन्दरीम्। पद्मालयां पद्महस्तां पद्मसम्भवसेवितां पद्मरागनिभां वन्दे देवीं त्रिपुरसुन्दरीम्। पञ्चबाणधनुर्बाण पाशाङ्कुशधरां शुभां पञ्चब्रह्ममयीं वन्दे देवीं त्रिपुरसुन्दरीम्। षट्पुण्डरीकनिलयां षडाननासुतामिमां षट्कोणान्तस्थितां वन्दे देवीं त्रिपुरसुन्दरीम्। हरार्धभागनिलयाम् अम्बामद्रिसुतां मृडां हरिप्रियानुजां वन्दे देवीं त्रिपुरसुन्दरीम्। अष्टैश्वर्यप्रदाम् अम्बाम् अष्टदिक्पालसेविताम् अष्टमूर्तिमयीं वन्दे देवीं त्रिपुरसुन्दरीम्। नवमाणिक्यमकुटां नवनाथसुपूजितां नवयौवनशोभाढ्यां वन्दे त्रिपुरसुन्दरीम्। काञ्चीवासमनोरम्यां काञ्चीधामविभूषितां काञ्चीपुरीश्वरीं वन्दे देवीं त्रिपुरसुन्दरीम्। इति श्रीत्रिपुरसुन्दरी स्तोत्रं सम्पूर्णम्।